यत्नेषु सर्वेषु अपि सर्वेष्वपि न अवकेशी नावकेशी केशी सह भोजेशिदुः इष्टबन्धुः भोजेशिदुरिष्टबन्धु त्वां सिन्धुज अवाप्य सिन्धुजावाप्य इदिव मत्वा सम्प्राप्तवान् सिन्धुजवाजिरूपः सिन्धुजवाजिरूप यत्नेषु सर्वेष्वपि नावकेशी केशी स भोजेशिदुरिष्टबन्धु त्वां सिन्धुजावाप्य इदिव मत्वा सम्प्राप्तवान् सिन्धुजवाजिरूपा गन्धर्वदाम् एषा गन्धर्वदामेष गदः अपि गदोऽपि रुचैर्नादैः समुद्वेजित सर्वलोकः समुद्वेजित गन्धर्वदामेष गदोऽपि रुचैर्नादैः समुद्वेजित सर्वलोका भवद्विलोगावधि गोपवाडीं प्रमर्द्य पापः पुनः आपतद् त्वां प्रमर्द्य पाप पुनरापतत् त्वां गन्धर्वदामेष गदोऽपि रुचैर्नादैः समुद्वेजित सर्वलोका भवद्विलोगावधि गोपवाडीं प्रमर्द्य पाप पुनरापतत् त्वां तार्क्ष्य अर्पित अङ्ग्रेः तव तार्क्ष्यः एषः तार्क्ष्यार्पिताङ्ग्रेस्तव तार्क्ष्य एष चिच्छेब वक्षोभुवि नामपादं चिच्छेब वक्षोभुवि नामपादं भृगोः पद आघातकथां निशम्य भृगोपदाघातकथां निशम्य स्वेनाभिशक्यं तद् इदिव मोहाद् तार्क्ष्यार्पिताङ्ग्रेस्तव तार्क्ष्य एष चिक्षेप वक्षोभुवि नामपादं भृगोपदाघातकथां निशम्य स्वेनाभिशक्यं तदितीव मोहाद् प्रवञ्जयन्नस्य गुराञ्जलं द्रागमुं च चिक्षेपित दूरं सः मूर्छितः अपि हि अधिमूर्छितेन मूर्छितोऽपि ह्यधिमूर्छितेन क्रोधोष्मणा गादितुम् आदृतः त्वां प्रवञ्जयन्नस्य गुराञ्जलं अमुं च चिक्षेपित दूरं
प्रवञ्जयन्नस्य गुराञ्जलं द्रागमुं च चिक्षेपिदूरदूरं समूर्च्छितो बीह्यति मूर्च्छितेन क्रोधोष्मणाघादितुमादृतस्त्वाम् त्वं वाहदण्डे कृदधीः च वाहादण्डं न्यदाह तस्य न्यदास्तस्य मुगे तदानीं त्वं वाहदण्डे कृदधीश्च वाहादण्डं न्यदास्तस्य मुगे तदानीं तद् वृद्धि रुद्ध तद्वृद्धिरुद्ध श्वसनः तद्वृद्धिरुद्धश्वसनो गदासु सप्ती भवन् अयम् ऐक्यम् आगाद सप्ती भवन् अप्ययमैक्यमागाद त्वं वाहदण्डे कृदधीश्च वाहादण्डं न्यदास्तस्य मुगे तदानीं तद्वृद्धिरुद्धश्वसनो गदासु सप्ती भवन्नप्ययमैक्यमागाद आलम्बमात्रेण पशोः सुराणां प्रसादगे नूद्ने इव अश्वमेधे कृते त्वया हर्षवशाद् सुरेन्द्राः त्वां तुष्टुवुः केशव नामधेयम् आलम्बमात्रेण पशोऽसुराणां प्रसादगे नूद्न इवाश्वमेधे कृते त्वया हर्षवशात् सुरेन्द्रास्त्वां तुष्टुवुः केशवनामधेयम् कंसाय ते शौरिसुदत्वम् उक्त्वा तं तद्वधोत्कं प्रतिरुध्य वाजा कंसाय ते शौरिसुदत्वमुक्त्वा तं तद्वधोत्कं प्रतिरुध्य वाजा प्राप्तेन केशिक्षेपण अवसाने श्रीनारदेन त्वम् अभिष्टुदः अभूः श्रीनारदेन त्वमभिष्टुदो कंसाय ते शौरिसुदत्वमुक्त्वा तं तद्वधोत्कं प्रतिरुध्य वाजा प्राप्तेन केशिक्षेपणावसाने श्रीनारदेन त्वमभिष्टुदो भूः कदापि गोपैः सह काननान्ते निलायन क्रीडन लोलुपं त्वां मयात्मजः प्राप दुरन्दमायो व्योमाभिदः व्योमचरोपरोधि कदापि गोपैः सह काननान्ते निलायन क्रीडनलोलुपं त्वां मयात्मज प्रापदुरन्दमायो व्योमाभिदो व्योमचरोपरोधि सह चोर पालायिद वल्लवेषु
सचोरपालायिधवल्लवेषु चोरायिधः गोपशिशून् पशून् च चोरायिधो गोपशिशून् पशूंश्च गुहासु कृत्वा पिदते शिलाभिः गुहासु कृत्वा पिदते शिलाभिः त्वया च बुद्ध्वा परिमर्दितः अभूत् त्वया च बुद्ध्वा परिमर्दितोऽभूत् सचोरपालायिधवल्लवेषु चोरायिधो गोपशिशून् पशूंश्च गुहासु कृत्वा पिदते शिलाभिः त्वया च बुद्ध्वा परिमर्दितोऽभूत् एवं विदैः च अल्बुधकेलिभेदैः आनन्दमूर्च्छाम् अधुलां व्रजस्य एवं विदैश्चाल्बुधकेलिभेदैरानन्दमूर्च्छामधुलां व्रजस्य पदे पदे नूदनयन् असीमां पदे पदे नूदनयन्नसीमां परम् आत्मरूपिन् पवन ईशपायाः परात्मरूपिन् पवनेशपाया एवं विदैश्चाल्बुधकेलिभेदैरानन्दमूर्च्छामधुलां व्रजस्य पदे पदे नूदनयन्नसीमां परात्मरूपिन् पवनेशपाया।